ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य हल् सन्धिप्रकरणं तत्र गतपाठे समापितवन्तः। अस्य प्रकरणस्य अन्तिमः पाठः त्रयोविंशः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः तत्र छे च इति सूत्रं सर्वादौ पठितं। तस्य ह्रस्वस्य छे परे तुगागमः स्यात् संहितायाम् इति अर्थः पठितः। तत्र तस्य सूत्रस्य तत्र उदाहरणद्वयं साधितं स्वच्छाया शिवच्छाया इति। तत्र नाम कश्चन शास्त्रीयः क्रमः अत्र सूत्रक्रमः अस्माभिः दृष्टः। तत्र श्चुत्वस्य असिद्धत्वात् जष्ट्वेन दः भवति क्व स्वत् छाया इत्यवस्थायां। ततः चर्त्वस्य असिद्धत्वात् श्चुत्वेन जः भवति, तस्य चर्त्वेन चः भवति। पुनः लब्धस्य चकारस्य चोह्कु इत्यनेन तु कुत्वन्न भवति श्चुत्वस्य असिद्धत्वात् इति विशिष्टः कश्चन क्रमः तत्र शास्त्रोक्तः दृष्टः। यद्यपि सत्यं साक्षात् श्चुत्वेनापि तत्र चकारः लभ्यते, परन्तु सूत्रक्रमः शास्त्रीयः इत्थं भवति। सरलतया कदाचित् कस्मैचित् बोधनाय वयं साक्षात् अपि कथयामः स्वतछाया श्चुत्वे सति स्वच्छाया इति, परन्तु तत्र केवलं श्चुत्वमेव न, अन्यानि अपि कार्याणि भवन्ति इति। ततः तत्र अस्माभिः सूत्रं पठितम् आङ्माङोश्च इति। तत्र आङ्माङोः छे परे तुक् स्यात् इति अर्थः पठितः। पदान्ताद्वा इत्यनेन यः विकल्पः उच्यते तुकः, तस्य विकल्पस्य बाधनाय अयमारम्भः। अतः आच्छादयति माच्छिदति इत्यादीनि रूपाणि सिद्ध्यन्ति। अत्र नित्यतया एव दीर्घात् परतः तत्र दीर्घस्य तुगागमः भवति। एवं किल? नाम आ इति दीर्घस्य, मा इत्यत्र विद्यमानस्य च दीर्घस्य इत्यर्थः। ततः सूत्रम् अस्माभिः पठितं दीर्घात् इति। तत्र दीर्घात् छे परे तुक् स्यात् इति तस्य सूत्रस्य अर्थः अस्माभिः दृष्टः। तत्र कश्चन सिद्धान्तः अपि अस्माभिः दृष्टः। नाम प्रकृतेः पञ्चम्याः अपि श्रवणं भवति, सप्तम्याः अपि श्रवणं भवति, तथापि तत्र उभयनिर्देशे पञ्चमीनिर्देशो बलीयान् इति नियमः अत्र न प्रवर्तते। परन्तु अत्र भाषासेनासुराच्छायाशालानिशानाम् इति ज्ञापकात् दीर्घस्य एव अयं तुक् भवति, न तु छस्य। छस्य यदि तुक् स्यात् तर्हि तु चेच्छिद्यते इति दीर्घात् परतः तुक् न स्यात्, अपि तु छकारात् परः आगत्य तुक् कित्वात् तस्य अन्तावयवत्वेन तिष्ठेत्। तन्मा भूत् एतदर्थं तत्र दीर्घात् इति वक्तव्यं। नाम तत्र उभयनिर्देशे पञ्चमीनिर्देशो बलीयान् इति नियमस्य शैथिल्यं वक्तव्यम्, अथवा अत्र तस्य अप्रवृत्तिः वक्तव्या इति। ततः अन्तिमं सूत्रं पठितम् अस्माभिः पदान्तात् वा दीर्घात् पदान्तात् छे परे तुग् वा स्यात्, तेन लक्ष्मीच्छाया लक्ष्मीछाया इति विकल्पेन रूपद्वयम् अस्माभिः तत्र साधितम्। एवञ्च इदं हल्सन्धिप्रकरणम् अस्माभिः पठितम्। ततः नाम हल्सन्धिप्रकरणस्य तत्र गतपाठे व्याख्यायाम् अन्तिमा पङ्क्तिः अयमपि तुक् दीर्घस्यैव न तु छस्य उक्तज्ञापकात् इति पठिता। इतः अग्रे अस्माभिः पठनीयं वर्तते। इतः अग्रे अस्माकम् अद्यतनं प्रकरणं तावत्
विसर्गसन्धिप्रकरणं भवति। अतः विसर्गसन्धिप्रकरणे अस्मिन् विशिष्टाः केचन विचाराः अग्रे द्रष्टव्याः वर्तन्ते। प्रकृतप्रकरणे विसर्गसन्धिप्रकरणे विसर्गम् आदाय विशेषेण तत्र कार्याणि वक्ष्यन्ते इत्यपि अस्माभिः तत्र प्रकरणस्य आरम्भात् पूर्वमेव स्मर्तव्यं भवति। भवतु। एवञ्च विसर्गसन्धिप्रकरणस्य अयं प्रथमः पाठः आरब्धः भवति इति। तत्र व्याख्याता किं कथयति तत् पश्यामः। विसर्जनीयस्य सः, मूलेऽपि विसर्जनीयस्य सः इति पठितम्। उच्यते हल्सन्धिनिरूपणे प्रसङ्गादिदं व्याख्यातमपि प्रकरणानुरोधेन पुनरुपन्यस्तं विसर्जनीयपदानुवृत्तिप्रदर्शनार्थम् इत्युच्यते। नाम इदं सूत्रं तु पूर्वं पठितं वर्तते। हल्सन्धिप्रकरणे संस्कृता इत्यत्र एतेन विसर्जनीयः भवतु, परन्तु न तेन न भवति, अन्यथा वाशरी इति तस्य अपवादः स्थास्यति। अतः वाशरी इत्यस्यापि अपवादः तत्र सम्पुङ्कानां सो वक्तव्यः इति वार्तिकं वक्तव्यम् इत्यादि प्रसङ्गे अस्माभिः इदं सूत्रं पूर्वं पठितमेव वर्तते। पठितमेव अस्ति इति कृत्वा तर्हि किमर्थमत्र इदं सूत्रं पठितं तद्वदन्नस्ति। नाम पुनः किमर्थं पठ्यते तदुच्यते। नाम हल् सन्धिनिरूपणे प्रसङ्गादिदं व्याख्यातम् अपि, नाम तत्र प्रसङ्गवशात् व्याख्यातं, तत्रस्य प्रसङ्गः उपस्थितः, अतः प्रसङ्गवशात् व्याख्यातमिदं सूत्रं तत्रैव प्रकरणानुरोधात्। परन्तु अस्य वस्तुतः प्रकरणं किं? विसर्गसन्धिप्रकरणमेव। कुतः? यतः एतेन विसर्गविधानं क्रियते, विसर्गकार्यं क्रियते इति। कथयति व्याख्यातमपि प्रकरणानुरोधात् पुनरुपन्यस्तं विसर्जनीयपदानुवृत्तिप्रदर्शनार्थं। नाम पुनः अत्र उपन्यस्तं, पुनः अत्र तस्य उल्लेखः कृतः। कुतः? यतः विसर्जनीय इत्यस्य पदस्य अनुवर्तनम् अग्रिमं सूत्रं प्रति अपेक्षितम्। अतः एवं खलु। अतः प्रकृते इदं सूत्रं पुनः अत्र पठ्यते। अस्य उदाहरणमपि एकम् अत्र प्रदीयते। तच्च एवं विष्णुस्त्रातेति। विष्णुशब्दात् सुप्रत्यये तस्य ऋत्वे विसर्गे सति विष्णुः त्राता इति स्थिते सत्वम् इति। विष्णुशब्दात् सुप्रत्ययः, एवं खलु। विष्णु सुत्राता, तस्य सुप्रत्ययस्य स इति अवशिष्यते। तस्य ऋत्वस्य विसर्गः, एवं किल। केन विसर्गः? रेफस्य केन विसर्गः? खरवसानयोः विसर्जनीयः इत्यनेन विसर्गः। तस्य विसर्गस्य विसर्जनीयस्य सः इत्यनेन सूत्रेण विसर्जनीयत्वं भवति इति। तत्र भवन्तः अस्य निमित्तानि यदि पश्यन्ति, तत्र पठितम् एतत् सूत्रं यदि स्मरन्ति, तर्हि खरिविसर्जनीयस्य सः स्यात् इति तत्र अर्थः उक्तः। नाम खरिपरतः विसर्जनीयस्य सकारादेशः भवति इति। एतस्य निमित्तं भवति खर्। प्रकृते त्राता इत्यत्र यः तकारः सः खरि अन्तर्भवत्येव किल। अतः इति इमानि उदाहरणानि अस्य सूत्रस्य भवन्ति, एवं किल। एतावदुक्त्वा अग्रिमं सूत्रम् अधुना उच्यते। अग्रिमं च सूत्रं भवतीत्थं षट्परे विसर्जनीयः इति। तर्हि तत्र भवन्तः पश्यन्तः सन्ति एव, भवतां पुरतः अष्टाध्यायी अपि अस्ति एव। चतुस्त्रिंशं सूत्रं विसर्जनीयस्य सः, साक्षात् ततः अग्रिमं सूत्रं पञ्चत्रिंशं सूत्रं षट्परे विसर्जनीयः इति। तत्र विसर्जनीयस्य इत्यनुवर्तते। विसर्जनीयस्य इत्यस्य पदस्य अनुवर्तनं भवति। ततः
खरवसानयोः इत्यतः खरग्रहणं मण्डूकप्लुत्या अनुवर्तते। नाम कूर्दनं कृत्वा आगच्छति अत्र, एवं किल। यतः खरवसानयोर्विसर्जनीयः इति तु तत्र 15 सूत्रं वर्तते अस्मिन्नेव पादे, इदं सूत्रं तु 35 वर्तते। समीचीनम्। अतः ततः अत्र खर इति स्वीक्रियते। अत्र एतादृशी शङ्का अपि न कर्तव्या। त्रिपाद्यां प्रति पूर्वं प्रति परस्य सिद्धत्वं, पूर्वं परं न जानाति इति कृत्वा तस्य कृते स्वकीयं पदमपि न प्रेषयति अनुवृत्त्यर्थम् इति एतादृशी शङ्का न कर्तव्या। कदाचित् पठनकाले छात्राः पृच्छन्ति, कुतः अनुवृत्तिः सूत्रेण न प्रेष्यते, तत्तु वयं नयामः न वा। सूत्रं स्वकीयं पदं न प्रेषयति अग्रे, तत्तु वयं लक्ष्यानुरोधेन तत्तत्पदं प्रकृते स्वीकुर्मः। समीचीनम्। अतः तत्र मण्डूकप्लुत्य अर्थात् कूर्दनं कृत्वा ततः तावत् दूरात् अत्र वयं वदामः आगच्छतु भोः, तर्हि तत्पदम् एवं चलित्वा तु आगन्तुं न शक्नोति, मध्ये तु बहुभिः सूत्रैः अवरोधः कृतः भवति। अतः तद् मण्डूकवत् कूर्दनं कृत्वा अस्माकं वचनं श्रुत्वा अत्र आगच्छति। सम्यक् तदेव कथितवान्। इत्यतः खरग्रहणं मण्डूकप्लुत्या अनुवर्तते व्याख्याता। ततः शरपरः यस्मादिति बहुव्रीहिः। क्व शरपरे इति सप्तमी अस्ति खलु। शर्परः यस्मात्, सः शर्परः, तस्मिन् शर्परे एवं रीत्या विग्रहः भवति कर्तव्यः। खरविशेष्यं नाम खरीति यत् सप्तम्यन्तम् अनुवृत्तं तद् अस्य विशेष्यं भवति। कस्य? शर्परे इति। शर्परे इति विशेषणं भवति। तदाह शर्परे खरीति। मूले सूत्रार्थं पश्यन्तु। शर्परे खरी विसर्जनीयस्य विसर्जनीयः न त्वन्यत्। शर्परे खरी विसर्जनीयस्य विसर्जनीयः एव, अन्यत् यत्किमपि तत्र न भवति। यत्किमपि प्राप्तं भवतु नाम तस्य अत्र प्रवृत्तिरेव न भवति इत्युच्यते। एवं किल। तदाह शर्परे खरी इति सूत्रार्थं मूले शर्परे खरी विसर्जनीयस्य विसर्जनीयः न त्वन्यत् इति उक्तं खलु। विसर्जनीयस्य विसर्गविधौ फलमाह भोः, किं भोः, विसर्गस्य विसर्गः एव आदेशः, किं प्रयोजनं तेन वा न वा। यः आदौ एव विसर्गः अस्ति तस्य विसर्गविधानेन किं प्रयोजनम् इति चेत् न त्वन्यत्, नाम अन्यत् किमपि यदि प्राप्तं भवति तत्र तर्हि तत् सुतरान् न भवति, केवलः विसर्गः एव भवति। अन्यस्य कस्यापि प्राप्तस्य तत्र बाध एव भवति। एतदर्थं तत्र इदं सूत्रम् आरभ्यते। एवं खलु। अतः तत् उदाहरणेषु स्पष्टीभविष्यति। अग्रे कथयति विसर्गस्य विसर्गविधानं तदितरपरिसङ्ख्यानार्थम् इति भावः। विसर्गस्य एव विसर्गविधानं यत् कृतं वर्तते तस्मात् इतरः अथवा भिन्नः यः वर्तते तस्य परिसङ्ख्यानार्थं, नाम तस्य अत्र विधानं न भवतु, तस्य अत्र प्रवृत्तिः न भवतु, एतदर्थं विसर्गस्य विसर्गविधानम् इति उच्यते। एवं किल। किं तदन्यत् इत्यतः अन्यत् किं तद् अग्रे, परन्तु आदौ उदाहरणानि दर्शयति। कहत्सरुः प्रथमम् उदाहरणं पुनः उच्यते। कहत्सरुः। द्वितीयम् उदाहरणं घनः क्षोभणः इति। एवं खलु। तर्हि कहत्सरुः इत्यत्र पश्यन्तु। कः इत्यत्र विसर्गः श्रूयते खलु। विसर्गः श्रूयते, तस्मात् परः अथवा तस्मात् परतः तादृशः खर् वर्तते किं, यस्मात् परतः शर् अस्ति।
इति चेत् सत्यं। कः इत्यस्मात् परतः तत्र खर् वर्तते, तकारः खर्यन्त्र भवति, तस्मात् च परतः शरपि वर्तते। कः? सकारः। अतः प्रकृते विसर्गस्य स्थाने विसर्गः एव भवति। अत्र विसर्जनीयस्य साहित्येन विसर्जनीयत्वं प्राप्तं भवति, परन्तु तस्य बाधः शर्वरे विसर्जनीयः इत्यनेन एव क्रियते, तदग्रे वक्ष्यते। इत्यनेन क्रियते, अर्थात् सः विसर्गः एव तत्र तिष्ठति। अतः कस्तरुः इति यदि विसर्गस्य अत्र सकारं कुर्मः तर्हि अयम् अनिष्टः प्रयोगः अथवा दुष्टः प्रयोगः भविष्यति। कस्तरुः इति। ततः घनाघनः क्षोभणः इत्यत्रापि तथैव वर्तते। अस्माभिः पूर्वं वासः क्षौमम् इत्यादि उदाहरणेषु तत्र चर्चा कृता। घनाघनः क्षोभणः वेदस्य उदाहरणं भवति इदं। घनाघनः क्षोभणः यजुर्वेदे आयाति। तत्रापि विसर्गात् परतः खर् अस्ति, तस्मादपि परतः शर् अस्ति। अतः खर्कः ककारः, शर्कः शर्कः षकारः। अतः यद्यदपेक्षितं शर्वरे विसर्जनीयः इत्यस्मै सूत्राय तत्तत्सर्वम् अत्र लभ्यते। अतः विसर्गस्य प्रकृते ककारे परतः जिह्वामूलीयत्वं न भवति, अपि तु विसर्ग एव भवति इति। अतः घनाघनः क्षोभणः इति विसर्गयुक्तमेव रूपं भवति, अन्यत् अत्र विसर्गस्य यः कोऽपि आदेशो न भवति इति। एवं खलु? उदाहरणद्वयं पठित्वा व्याख्याता अग्रे कथयति। नाम व्याख्यात्रा एतदुदाहरणद्वये चर्चा न कृता, परन्तु तस्य अग्रिमया पङ्क्त्या ज्ञायते यद् व्याख्यात्रा एतदुदाहरणद्वयविषये चिन्तनं कृतं, तत् कृत्वैव अग्रिमां पङ्क्तिं कथयन्नस्ति इति। तत्र उच्यते किं तदन्यत् इत्यतः आह इति उक्तं खलु, न त्वन्यत्, अन्यत् किमपि न प्राप्नोति। तर्हि अत्र प्रकृतोदाहरणद्वये कहत्सरुः इत्यत्र घनाघनः क्षोभणः इत्यत्र च इह यथा यथं मूले उक्तं खलु, इह यथा यथं सत्त्वं जिह्वामूलीयश्च न। नाम यथा यथा अत्र यद्यत् प्राप्तं वर्तते, नाम यथा योग्यतं तत्र कहत्सरुः इत्यत्र सत्त्वम् अर्थात् विसर्जनीयस्य साहित्यनेन विसर्गस्य सकारादेशः। घनाघनः क्षोभणः इत्यत्र च जिह्वामूलीयत्वं यत्प्राप्तं तन्न भवति। तयोः प्रकृते प्रवृत्तिः न भवति। कुतः? विसर्जनीयस्य विसर्जनीयः एव इति निर्देशात् इति सूत्रस्य विधानात्। समीचीनं। ततः तत्र यथा यथमिति विलक्षणः प्रयोगः मूले यः कृतः तस्य प्रयोगस्य विषये उच्यते। यथा स्वे यथा यथम् इति निपातितं, नाम प्रकृते यथास्वे यथा यथमिति एकं सूत्रम् अग्रे पठिष्यते। तेन यथास्वे अर्थे गम्यमाने यथा यथम् इति शब्दः अत्र निपातितः। कः अर्थः तस्य? यथा सम्भवं, नाम यथा यस्य यत्र सम्भावना वर्तते प्राप्तेः, क्व उपरि उक्तयोः द्वयोः प्रयोगयोः मध्ये। यथा कहत्सरु इत्यत्र विसर्जनीयस्य सम्भावना भवति, अर्थात् प्राप्तिः भवति। घनाघनः क्षोभणः इत्यत्र जिह्वामूलीयस्य सम्भावना अर्थात् सम्प्राप्तिः भवति। अतः यथा यथम् इत्युक्तम्, अर्थात् यथा सम्भवम् इति तस्य अर्थः अस्माभिः ग्राह्यः। एवं खलु? तदेव अग्रे कथयति। कहत्सरुरित्यत्र सत्त्वं घनाघनः क्षोभणः इत्यत्र कुप्वोः इति जिह्वामूलीयश्च न भवति इत्यर्थः खलु। नाम घनाघनः क्षोभणः इत्यत्र विसर्गस्य कुप्वोः कपौच कुप्वोः कपौच इत्यनेन सूत्रेण जिह्वामूलीयत्वं न भवति इत्यर्थः।
अतः कः सरुः घनाघनः क्षोभणः इति रूपद्वयमेव भवति इत्यर्थः। तच्चास्माभिः पूर्वं हल्सन्धिप्रकरणे अपि पठितम् आसीत्, भवन्तः स्मरेयुः। अग्रे कथयति तथा च इति जातं। तथा च सत्त्वस्य कुप्वोः इत्यस्य च, सत्त्वस्य नाम विसर्जनीयस्य सः इत्यस्य, कुप्वोः कफ़्वौ च इत्यस्य च अयम् अपवादः इत्युक्तं भवति। नाम अनयोः अयम् अपवादः भवति इत्युक्तं भवति। एवं किल। कः शर्परे विसर्जनीयः इति वा न वा? परन्तु कुप्वोः कफ़्वौ च इत्यत्र अस्माभिः कश्चन विचारः पठितः खलु पूर्वं। तत्र उक्तं क्व कुप्वोः कफ़्वौ च इति सूत्रे, भवन्तः स्मरेयुः, येन नाप्राप्तिन्यायेन विसर्जनीयस्य सः इत्यस्य एव अयम् अपवादः, न तु शर्परे विसर्जनीयः इत्यस्य। तत्र यः विचारः अस्ति सः पूर्णतया अवगन्तव्यः, नाम अस्माभिः पठितः, श्रुतः, अवगतश्च। अतः तद् अधुना इतोपि सूक्ष्मतया ज्ञायते यत् कुप्वोः कफ़्वौ च इति सूत्रं शर्परे विसर्जनीयः इत्यस्य अपवादः न भवति, अपि तु शर्परे विसर्जनीयः इति सूत्रमेव कुप्वोः कफ़्वौ च इत्यस्य अपवादः भवति इति। एवं खलु। यथा परन्तु शर्परे विसर्जनीयः इत्यपि अपवादः, आम्, घनाघनः क्षोभणः इत्यस्य पक्षे इति रूपसाधनपक्षे तु शर्परे विसर्जनीयः इति तत्प्रबाध्य एव प्रवर्तते। कहत्सरु इत्यत्र तु तस्य प्रवृत्तिः नास्ति, अतः तत्र अस्य कुप्वोः कफ़्वौ च इत्यस्य अपवादत्वं न भवति इति। एवं खलु। अतः एवं रीत्या अत्र सङ्गतिः कर्तव्या। ततः वाशरि इति अग्रिमं सूत्रम् अस्ति। तत्र साक्षात् शर्परे विसर्जनीयः इत्यतः अग्रिमम् एव सूत्रम् अष्टाध्याय्याम् इदं भवति। प्रकृते अपि तथैव पठितं वर्तते। वाशरि इति विसर्जनीयस्य सः शर्परे विसर्जनीयः वाशरि इति। तत्र द्वे पदे, वा इति एकं पदं, शरि इति चापरं पदं। तत्र शर् इति शब्दस्य सप्तमी विभक्तेः एकवचने शरि इति रूपं भवति इत्यर्थः। समीचीनम्। ततः विसर्जनीयस्य इति, विसर्जनीयः इति च अनुवर्तते। नाम अत्र किं किम् अनुवर्तते तद् कथयन् अस्ति। विसर्जनीयस्य सः इत्यस्मात् विसर्जनीयस्य इति अनुवर्तते। विसर्जनीय शर्परे विसर्जनीयः इत्यस्मात् सूत्रात् विसर्जनीयः इति अनुवर्तते। विसर्जनीयः इति च नाम विसर्जनीयस्य एव भवति इति वयं जानीमः। एवं खलु। तत्र कथयति विसर्गस्य विसर्गविधानं च तस्य सत्त्वपरिसङ्ख्यानार्थं, नाम विसर्गस्य विसर्गविधानमेव तस्य विसर्गस्य स्थाने यत् सत्त्वं प्राप्तं भवति तस्य परिसङ्ख्यानार्थं, नाम तस्य निवारणार्थम् इति। एवं खलु। वस्तुतः परिसङ्ख्यानम् इत्यस्य परिगणनम् इत्यपि अर्थः भवति, परन्तु उपरि अपि तत्र एकां पङ्क्तिं खलु पठितवान्, पश्यन्तु। न तु अन्यदिति व्याख्यायां पश्यन्तु। विसर्गस्य विसर्गविधानं तदितरपरिसङ्ख्यानार्थम् इति भावः। नाम तस्मात् भिन्नं यद् वर्तते तस्य निवृत्त्यर्थं परिसङ्ख्यानं भवतु, एतदर्थं। नाम निवृत्तिपरकं परिगणनं भवतु इति अत्र अर्थः ग्राह्यः, यदि परिगणनम् इति अर्थः स्वीकर्तव्यः। शास्त्रान्तरीयः यदि अर्थः अत्र गृहीतः स्यात् तर्हि तु द्रष्टव्यं। कदाचित् मीमांसादिशास्त्रेषु परिसङ्ख्यानस्य परित्यागः इत्यपि अर्थः भवितुम् अर्हति, तद्द्रष्टव्यम्। किमुच्यते? विसर्गस्य विसर्गविधानं च तस्य सत्त्वपरिसङ्ख्यानं, नाम विसर्गस्य विसर्गविधानं कुतः? तस्य विसर्गस्य स्थाने यत् सत्त्वं प्राप्नोति तस्य सत्त्वस्य प्राप्तेः परिगणं, तस्य सत्त्वस्य
सम्प्राप्तेः निषेधस्य परिसङ्ख्यानार्थम् इति तत्र विशेषः। एवं किल। अग्रे उच्यते वाग्रहणाच्च सत्त्वपरिसङ्ख्यानं पाक्षिकम्। नाम सत्त्वस्य परित्यागः यः वर्तते सः सत्त्वस्य परित्यागः वाग्रहणसामर्थ्यात् पाक्षिकः भवति। अतः सत्त्वस्य परित्यागस्य यत् परिगणनं वर्तते तत् पाक्षिकं वर्तते इत्यर्थः। किमपि नास्ति, सरलतया भाषया यदि वदामि, विसर्गस्य विसर्गविधानं भोः सत्त्वं निवृत्तं भवतु तदर्थं। सा च सत्त्वनिवृत्तिः। सत्त्वनिवृत्तिः नाम सकारस्य निवृत्तिः इति। एकं सत्त्वं भिन्नं वर्तते, तत्र तु तकारद्वयं भवति। तत् सतः भावः सत्त्वं, प्रकृते तु सस्य भावः सत्त्वम्, अर्थात् सकारस्य भावः सत्त्वम् इति अर्थः अत्र वर्तते। अतः व्याख्यातुः विशिष्टां भाषां श्रुत्वा कदाचित् वयं भ्रमं न प्राप्नुयामः इति एतदर्थं प्रसङ्गानुरोधेन तत्र शब्दानाम् अर्थनिर्णयः अस्माभिः कर्तव्यः इति काचित् महती अपेक्षा आवश्यकता वा भवति। तदाह शर्पर इत्यादिना नाम सूत्रार्थं पश्यन्तु। शरीपरे विसर्जनीयस्य विसर्जनीयः एव वा स्यात्। नाम यदि केवलः शर्परतः वर्तते, गतसूत्रस्य कः विषयः? खर्परे शर्परे खरि इति तस्य विषयः। प्रकृते तु उच्यते केवलः यदि शर्प्रत्याहारस्थः वर्णः परतः भवति तदा तस्य विसर्गस्य विसर्गः एव वा स्यात्, अर्थात् विकल्पेन भवति इत्यर्थः। एवं किल। तर्हि तत्र उदाह्रियते, तत्र उदाहरणं प्रस्तौति। उदाहरणं किमस्ति चेत् हरिष्येत इति। मूले पश्यन्तु, हरिः शेते। तत्र हरिष्येते इति रूपद्वयं मूले लिखितम् अस्ति, परन्तु मूलतः का स्थितिः अत्र भवति? हरिस् शेते इति स्थितिः भवति। कुतः? हरिशब्दात् सुप्रत्ययः आयाति, तस्य स इति अवशिष्यते। हरिस् शेते। एवं किल। तस्य ऋत्वं भवति, ऋत्वस्य विसर्गः भवति। एवं खलु। केन विसर्जनीयस्य सः? परतः खर् अस्ति एव। अतः हरिः शेते इत्यवस्थायां तत्र कथयति विसर्गस्य विसर्जनीयपक्षे सत्त्वपरिसङ्ख्याने रूपम् इति। नाम विसर्जनीयस्य विसर्जनीयः एव भवति यस्मिन् पक्षे, अपि च सत्त्वस्य परिसङ्ख्यानं भवति, अर्थात् सत्त्वविधानस्य परिगणनस्य परित्यागः यत्र भवति, अर्थात् सत्त्वस्य त्यागः यत्र भवति यस्मिन् पक्षे, परि उपसर्गपूर्वक तत्र तादृशः अर्थः ग्राह्यः। नाम यस्मिन् पक्षे केवलः विसर्गः एव भवति, सत्त्वं न भवति, तस्मिन् पक्षे हरिः शेते इति उदाहरणं भवति। समीचीनम्। ततः प्रकृते विद्यमानः यः विसर्गः तस्य विसर्गस्य श्चुत्वं भवति, तदेव अग्रे नैव तस्य विसर्गस्य पक्षे सकारः भवत्येव। केन? वा शरी पक्षे तस्य विसर्गः सत्त्वं भवत्येव, विसर्गस्य सत्त्वं भवत्येव। अतः हरिस् शेते इति स्थितौ अग्रे किं भवति तद् कथयति। विसर्गस्य विसर्गविध्यभावपक्षे सत्त्वे सति, नाम विसर्गस्य यस्मिन् पक्षे विसर्गविधिः न क्रियते, सत्त्वे सति नाम सकारादेशे सति सस्य श्चुत्वेन शकारे रूपम् इति। नाम यः सकारः भवति तस्य श्चुत्वेन शकारे रूपं भवति इति। अतः स्तोश्चुनाश्चु तावदेव। हरिस् शेते यथा पूर्वं रामश्येते इति साधितं खलु, तद्वदेव हरिष् शेते हरिष्येते इति रूपं सिद्धं भवति इति। विकल्पेन रूपद्वयम् आयाति। एवं खलु इति एतत् सूत्रगतानि इमानि उदाहरणानि अत्र दृष्टानि। नाम एकमेव उदाहरणं विकल्पेन दृष्टम्, अन्यानि बहूनि उदाहरणानि तत्र अन्यान्यपि भवितुम् अर्हन्ति। अग्रे उच्यते
खर्परे शरी वा विसर्गलोपो वक्तव्यः इति वार्तिकम् अग्रे उच्यते। तस्य वार्तिकस्य पदच्छेदः अथवा पदपरिचयः। खर्परे इति सप्तमीविभक्तेः एकवचनं। तत्र विग्रहः खर्परः यस्मात् सः खरपरः, तस्मिन् खरपरे विशेषणपदमिदं भवति। कस्य? श्यरि इत्यस्य। खरपरे शरि वा विसर्गलोपो वक्तव्यः, नाम विकल्पेन विसर्गलोपः भवति इति। इमानि सर्वाणि अपि विधानानि अस्माभिः गतप्रकरणेषु कथञ्चित् स्मृतानि एव सन्ति। अत्र विशेषः यः न स्मृतः सः तु अग्रे आगमिष्यति सद्यः, परन्तु तथापि प्रकरणानुरोधेन अधुना पठ्यमानमस्ति इति कृत्वा इदानीं व्याख्यासहितम् अत्र सूक्ष्मवीक्षिकां विधाय अस्माभिः पूर्णतया स्पष्टता कर्तव्या। वार्तिके वा इति अव्ययपदं विसर्गलोपः, विसर्गस्य लोपः विसर्गलोपः इति प्रथमान्तं वक्तव्यः, वक्तव्यः इत्यपि प्रथमान्तं भवति। सम्यक् तत्र उच्यते खर्परः यस्मात् इति बहुव्रीहिः इति तत् विग्रहः दर्शितः। शरविशेष्यं खर्परके शरि, वार्तिकस्य अर्थं कथयति अधुना। नाम शरविशेष्यं भवति, नाम शरि इति पदं विशेष्यं भवति। कस्य? खरपरे इत्यस्य। अतः सूत्रार्थः एवम् आगच्छति, अग्रे पश्यन्तु। खरपरे शरि, खरपरे शरिपरे नाम तादृशे शरिपरतः यस्मात् शरः परतः खरवर्णः भवति। खर्परे शरिपरे विसर्गस्य लोपविकल्पः वक्तव्यः इत्यर्थः। यः विसर्गः वर्तते तस्य विसर्गस्य लोपस्य विकल्पः कथनीयः इति। ततः लोपाभावपक्षे वा शरीति भवति इति। नाम यस्मिन् पक्षे लोपः न भवति तस्मिन् पक्षे तु वा शरी इत्यनेन तत्र विसर्गस्य विकल्पेन विसर्गः भवति। अर्थात् स्थितित्रयमत्र लप्स्यते। विसर्गस्य लोपः, विसर्गयुक्तं रूपं, विसर्गस्य सकारयुक्तं च रूपं। पक्षे वाशरी इत्यस्य अवकाशः अत्र वर्तते। अतः वाशरी इत्यनेन तु आदौ एव विकल्पेन रूपद्वयं निर्मीयते। वाशरीति विकल्पसहितं सूत्रं यदि खर्परे इति वार्तिकस्य विकल्पपक्षे उपस्थितं तर्हि वार्तिकस्य विकल्पेऽपि विकल्पः एतेन करिष्यते इत्यर्थः। ज्ञायते? न ज्ञायते यदि उदाहरणेषु स्पष्टीभविष्यति। नाम खर्परे शरी इति वार्तिकेन विकल्पेन विसर्गलोपः वक्तव्यः। तर्हि पक्षे किं? पक्षे किमिति चेत् वाशरी इति वार्तिकम् इति सूत्रं पक्षे प्रवृत्तं भविष्यति। तेन प्रकृते विकल्पेन लोपः भवति। एकस्मिन् पक्षे तादृशं रूपं, विसर्गयुक्तं रूपम् एकं, द्वितीयं रूपं, विसर्गयुक्तम् एकं रूपं, तृतीयं रूपम्, एवं रीत्या त्रीणि रूपाणि अत्र लप्स्यन्ते। उदाहरति तत्र मूले किं? रामस्थाता तत्र उच्यते। रामस्थातेति तत्र स्थितिं दर्शयति। रामः स्थातेति विसर्गे इति स्थिते तत्रापि मूलतः कथं स्थितिः? रामस् स्थाता, सस्य रुत्वं रेफस्य विसर्गः खलु खरवसानयोः विसर्जनीयः इत्यनेन। तर्हि रामः स्थाता इत्यवस्थायां विसर्गलोपे, नाम केन विसर्गलोपः? खर्परे शरी वा विसर्गलोपो वक्तव्यः। तर्हि तस्य यानि निमित्तानि सन्ति तानि निमित्तानि अत्र वर्तन्ते वा इति द्रष्टव्यं। विसर्गात् परतः खर् अस्ति वा इति चेत् अस्ति, नैव शर् अस्ति वा इति चेत् अस्ति। सः कः? स्थाता इत्यत्र विद्यमानः सकारः शर् प्रत्याहारे अन्तर्भवति। ततः अपि परतः किं? खर् वर्णः अस्ति वा इति चेत् अस्ति। खफ झठथ थकारः खरि अन्तर्भवति, अतः तत्सर्वमत्र अस्ति। अतः रामः स्थाता इत्यत्र यः अयं विसर्गः वर्तते तस्य विसर्गस्य लोपः भवति। अतः रामस्थाता इति सिद्ध्यति।
अतः एतादृशसन्दर्भेषु किञ्चित् जागरूकैः भाव्यं। कदाचित् राम इत्यत्र विसर्गमदृष्ट्वा सम्बोधनम् इदं वर्तते इति तु तत्र न शङ्कनीयं। यद्यपि सम्बोधनं भवितुमर्हति, परन्तु प्रसङ्गः तत्र द्रष्टव्यः, सम्बोधनम् अत्र विवक्षितं वा न वा इति। एवं खलु। अतः कथयति रामः स्थाता इति स्थिते विसर्गलोपे अविसर्गम् एकसकारं रूपम्, अर्थात् विसर्गरहितम् एकसकारं रूपम् अत्र भवति इत्यर्थः। अग्रे उच्यते एवं हरिस्फुरति इत्यत्रापि इति। हरिस्फुरति इत्यत्रापि तथैव। एवं किल। वा न वा। अतः हरि इत्यस्मात् परतः विसर्गः वर्तते, ततः शर्परे खर् वर्तते। अतः शर्परे खरि क्षन्तव्यः, खर्परे शर् वर्तते। नाम तादृशः शर् परतः वर्तते यस्मात् परतः खर् वर्तते। सः शर्कः सकारः, तस्मात् परतः खर्कः फकारः। अतः तत्र हरि स्फुरति इत्यत्र विसर्गलोपः भवति। सम्यक्। पक्षे इति उपरि उक्तं, पक्षे विसर्गे सत्त्वे च त्रैरूप्यम् इति। एवं खलु। नाम पक्षे तत्र मूले तु एकमेकमेव रूपं दत्तं। पक्षे किं विसर्गयुक्तं, किं रामः स्थाता, हरिः स्फुरति इति। परन्तु तत्र सत्त्वम् अपि भवति। नाम वाशरी इत्यनेन सत्त्वं, नाम विकल्पेन खलु विसर्गस्य विसर्गादेशः उच्यते। अतः तस्य यदि उपस्थितिः तर्हि पक्षे विसर्गोऽपि भवति, सत्त्वमपि भवति इत्यर्थः। अतः तत्र रामस्थाता इत्यत्र मध्ये विसर्गस्य सकारः अपि आगमिष्यति। रामस् स्थाता, रामस्थाता इति तृतीयं रूपं लप्स्यते। एवमेव हरिस्फुरति इत्येकं रूपं, हरिः स्फुरति इति एकं रूपं, हरिस्फुरति अर्थात् हरिस् स्फुरति इति सकारद्वयेन युक्तमपि एकं रूपं तत्र लभ्यते। एवं किल इति आहत्य त्रीणि रूपाणि लब्धानि भवन्ति। तदेव व्याख्याता कथयन्नस्ति। विसर्गस्य लोपाभावपक्षे वाशरीति विसर्गे सति सविसर्गम् एकसकाररूपम्, तदुभयाभावे तु सत्त्वे सति द्विसकाररूपम् इति रूपद्वयम्। अर्थात् आहत्य प्रकृते वाशरी इत्यनेन रूपद्वयं लभ्यते। एवं खलु। तत्र अग्रे कथयति ततश्च लोपपक्षसिद्ध अविसर्गैकसकाररूपसङ्कलनया त्रीणि रूपाणि इति। एवं किल। नाम लोपपक्षसिद्धविसर्ग, नाम यस्मिन् पक्षे लोपः भवति, यस्मिन् पक्षे तत्र विसर्गः सिद्धः भवति, यस्मिन् च पक्षे एकसकारयुक्तं रूपं भवति। एवं खलु। किमुक्तं पुनः अत्र पङ्क्तौ किञ्चित् समन्वयनमस्याः किञ्चित् जागरूकतया कर्तव्यं। ततश्च इत्यतः ततश्च लोपपक्षसिद्धविसर्गैकसकाररूपसङ्कलनया इति। नाम लोपपक्षसिद्ध अविसर्ग एकसकाररूपसङ्कलनया। तर्हि तत्र लोपपक्षसिद्ध अविसर्ग इति उच्यते, तर्हि कथं तत्र समन्वयनम् इति द्रष्टव्यं। नाम लोपपक्षे लोपः भवति सम्यक्, यस्मिन् पक्षे लोपः भवति विसर्गस्य, ततः तत्र एकं रूपं सम्यक्, ततः लोपपक्षसिद्धाविसर्ग इति अस्ति अग्रे, सिद्धाविसर्गैकसकाररूपसङ्कलनया सिद्धाविसर्ग। तर्हि लोपपक्षसिद्धौ इति वक्तव्यं वा इति भाति। लोपपक्षसिद्धौ अविसर्गैकसकाररूपसङ्कलनया। यदि तु अत्र सप्तम्यन्तं स्वीक्रियते तर्हि लोपपक्षसिद्धौ अर्थात् लोपपक्षस्य सिद्धौ सत्यां
विसर्गैकसकाररूपसङ्कलनया नाम एकः लोपपक्षः एकः विसर्गपक्षः परन्तु एकसकाररूपसङ्कलनया इति उच्यते खलु। अथवा विसर्गस्य एकः सकारः इति आदेशः भवति इति वा वक्तव्यम्। आहत्य त्रीणि रूपाणि नाम अत्र इदमेव एतस्य विवक्षितं वर्तते। लोपपक्षे एकं रूपं, यस्मिन् पक्षे लोपः न भवति तस्मिन् पक्षे वाशरी इत्यनेन विसर्गः, अपि च पक्षे तत्र विसर्गस्य सकारः अपि लभ्यते। नाम विसर्गस्य स्थाने तु एकः एव सकारः आगच्छति, एवं किल। परन्तु स्थाता, स्फुरति इत्यादि शब्दानाम् अथवा पदानां यः स्वाभाव्येन सकारः वर्तते सः सकारः तत्र उपलब्धः भवति, अर्थात् आहत्य तत्र सकारद्वयं श्रूयते प्रयोगद्वये अपि इत्यर्थः। एवं खलु। अतः एवं रीत्या एतेषां रूपाणां तत्र नाम प्रकृते त्रीणि रूपाणि एवं रीत्या लभ्यन्ते इति अस्माभिः अवधानं कर्तव्यम् इति। एतद्वार्तिकगतः कश्चन विशेषः अत्र उक्तः। तदेव मूले उक्तमेव पक्षे विसर्गे सत्त्वे च त्रैरूप्यम् इति निर्दुष्टा पङ्क्तिः वर्तते। व्याख्यात्र किञ्चित् लोपपक्षसिद्धाविसर्गैकसकाररूपसङ्कलनया इति पङ्क्तेः समन्वयनाय किञ्चित् तत्र क्लेश इव जायते। कुतः? यतः कथं तस्य विग्रहः कर्तव्यः इति चेत् यदि लोपपक्षम् इति स्वीकुर्मः, लोपपक्षः सिद्ध अविसर्ग नाम तद् न युज्यते, अथवा लोपपक्षसिद्धौ अविसर्ग एकसकाररूपसङ्कलनया इति वा अत्र वक्तव्यं स्यात् इति मम भाति। विशेषस्तु अस्याः नाम एतस्य समस्तपदस्य लोपपक्षसिद्धाविसर्गैकसकार इत्यादि पदस्य तत्र विग्रहसङ्गतिप्रकारः प्रकृते, नाम यथा त्रीणि रूपाणि अपि लभ्येरन् त्रयाणां रूपाणां सम्प्राप्त्यर्थम् अस्य दीर्घस्य पदस्य विग्रहसङ्गतिप्रकारः विशेषस्तु चिन्त्यः। परन्तु प्रकृते विवक्तुः व्याख्यातुः च या विवक्षा वर्तते सा विवक्षा तु तत्र भवतां पुरतः मया उपस्थापिता एव। तत्र प्रकृतप्रकरणमपि प्रमाणं भवति, त्रीणि रूपाणि तत्र अपेक्षितानि भवन्ति इति एतदर्थम्। समीचीनं। ततः तत्र अग्रे उच्यते व्याख्यात्रा किं कुप्वोः कफ्पौ च, मूले उक्तं खलु कुप्वोः कफ्पौ च इति पूर्वं पठितं सूत्रं पुनः पठितं मूले। तस्यापि विसर्गेण सह अतीव समीपस्थः सम्बन्धः वर्तते इति कृत्वा तत्र अग्रे कथयति व्याख्याता हल्सन्धिनिरूपणे व्याख्यातमप्येतत् प्रकरणानुरोधात् पुनरुपन्यस्तम् इति। नाम यद्यपि इदं सूत्रं हल्सन्धिप्रकरणे निरूपितं, तत्र व्याख्यातं विशेषेण एतत् सूत्रमादाय तत्र अस्माभिः चर्चा कृता, प्रौढः चर्चा, सिद्धान्तपूर्वकं तत्र चर्चा विहिता। एवं किल। तर्हि अत्र कुतः इति चेत् तदेव प्रकरणानुरोधेन पुनरुपन्यस्तं, नाम नाम विसर्गस्य प्रकरणं वस्तुतः अधुना आरब्धमिति कृत्वा तत् प्रकरणानुरोधेन अत्र पुनः इदं सूत्रं पठ्यते, किञ्च पुनः अस्य सूत्रस्य विषये अत्र चर्चा क्रियते। नाम अस्य उदाहरणानि अत्र अधुना आगत्य दास्यन्ते। पूर्वं तु प्राप्तिव्याजेन इदं सूत्रं तत्र प्रदर्शितं न, पूर्वं यद्यपि उदाहरणानि अपि दृष्टानि एव नृणुः पाहि इत्यादिषु। समीचीनं। ततः अग्रे व्याख्याता किं कथयति? अस्य च अर्थः अस्माभिः पठितः एव वर्तते। नाम विसर्गस्य क्रमाज्जिह्वामूल्योपद्मानीयौ स्तः कुप्वोः परयोः, अर्थात् कवर्गः यदि परतः भवति, पवर्गो वा यदि परतः भवति तदा विसर्गस्य स्थाने जिह्वामूल्योपद्मानीयौ भवतः इति। सम्यक्।
आम् व्याख्याता कथयति कः करोति इति जिह्वामूलीयपक्षे मूले पक्षे कः करोति कः करोति कः खनति कः खनति इति तर्हि कः करोति इति जिह्वामूलीयपक्षे रूपं भवति इत्यर्थः। कः करोति इति विसर्गपक्षे कः करोति इत्यत्र तु विसर्गपक्षो वर्तते इत्यर्थः। सम्यक्। अग्रे कथयति एवमग्रेपि नाम एवमेव अनया रीत्यैव अग्रेपि अस्माभिः ज्ञातव्यम् इत्यर्थः। समीचीनम्। नाम अग्रेपि नाम तदेव कः पचति कः पचति कः पचति पवर्गस्थः पकारः परतः वर्तते नैव ततः अपि पूर्वं किं कः खनति कः खनति एवं किल। अतः कवर्गस्य खकारः परतः वर्तते अतः विसर्गस्य अर्धविसर्गादेशः जिह्वामूलीयत्वेन कः खनति इति सिद्ध्यति। विकल्पेन खलु एषा व्यवस्था अतः पक्षे तत्र विसर्गोऽपि भवति कः खनति इति उच्यते। एवं पवर्गस्य पकारे परतः कः पचति इति उपधमानीयपक्षे कः पचति इति विसर्गपक्षे। एवमेव फलति इत्यस्य फकारे परतः कः फलति इति उपधमानीयपक्षे कः फलति इति उपधमानीयपक्षे कः फलति इति तत्र विसर्गस्य पक्षे। तर्हि अत्र भवन्तः एकां जिज्ञासां कर्तुं शक्नुयुः। का सा जिज्ञासा इति चेत् भोः ककारे परतः खकारे परतः एव कवर्गस्य उदाहरणद्वयमेव प्रदर्शितम्। कवर्गस्य अन्यवर्णत्रयं यद् वर्तते गा घ ङ किं तस्मिन् परतः तत्र विसर्गस्य यः कोऽपि आदेशो न भवति वा अथवा तत्र पवर्गे अपि एवमेव पकारे परतः कः पचति कः पचति अथवा फकारे परतः कः फलति कः फलति इति उदाहरणद्वयमेव भवद्भिः अत्र प्रदत्तम्। अतः तस्मिन् परतः किं प्रकृते जिह्वामूलीयत्वं वा उपधमानीयत्वं न भवति वा इति चेन्न भवति। कः गच्छति इत्येव अथवा को गच्छति इत्येव तत्र सन्ध्यन्तरम् अग्रे वक्ष्यते। तत्र हसिच इत्यादिभिः उत्वादिव्यवस्था भवति तद् अग्रे वक्ष्यते एवं खलु। अतः कवर्गे अपि ककारे खकारे एव परतः पवर्गे अपि पकारे फकारे च परत एव एषा जिह्वामूलीयोपध्मानीयव्यवस्था भवति इति सर्वदा अवगन्तव्यं। सम्यक्। इति कश्चन विशेषः अत्र स्पष्टीकर्तव्यः। अग्रे अस्माकं नितान्तं तत्र सौकर्यं भविष्यति। सम्यक्। एवञ्च प्राक्तनप्रकरणे पठितमपि इदं सूत्रं प्रकृते प्रसङ्गवशात् व्याख्यातं तस्य च अस्माभिः पठनं कृतम्। अतः एतद्विषये वयं समग्रतया अधुना ज्ञातवन्तः। यद्यपि पूर्वमपि ज्ञातमासीत् परन्तु पूर्वं तु पाक्षिकं जिह्वामूलीयत्वं तत्र अस्माभिः पठितं। यद्यपि इदमपि पाक्षिकमेव परन्तु तदेव पुंस्कोकिलः इत्यादिषु केवल जिह्वामूलीयो तत्र जिह्वामूलीयविसर्गयुक्तमेव रूपं न भवति स्म खलु। तत्र तु ऋत्वस्य एव तत्र विकल्पः भवति स्म इति कृत्वा तत्र अस्माभिः विकल्पयुक्तानि रूपाणि तत्र दृष्टानि। सर्वेषु अपि तत्र अनयोः प्रवृत्ति आमां पक्षे अनुस्वारः अपि भवति स्म इति नैव तत्र प्रायः सर्वेषु अपि रूपेषु जिह्वामूल्यं विसर्गः एव लक्षितः। सत्यं सत्यम्। आम् ऋत्वं भवत्येव ऋत्वाय तत्र विकल्पः नास्ति। सत्यं पुंस्कोकिलः पुंस्कोकिलः पुंस्पुत्रः पुंस्पुत्रः इत्यादीनि रूपाणि। अस्तु भवतु नाम आम् प्रसङ्गानुरोधेन इदं सूत्रम् अत्र व्याख्यातम् इति एतावान् विषयः अस्मिन् सूत्रे अस्ति विशेषः। सम्यक्। तदधुना वयं
अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं भवति एवं। कथं? सोपदादौ इति। तत्र प्रथमं पदं भवति सः, द्वितीयं पदं भवति अपदादौ इति। सः इति तत्र प्रथमाविभक्तेः एकवचनस्य पदं भवति, एकवचनस्य रूपं भवति। समीचीनं? कस्य शब्दस्य? अकारान्तस्य शब्दस्य। समीचीनं। तत्र च अवधानं कर्तव्यम्। अग्रे वक्ष्यते तत्र पदच्छेदविषये वक्ष्यते, पदपरिचये विषये वक्ष्यते, परन्तु अवधानं कर्तव्यं। प्रकृतसूत्रं तत्र वाशरि इत्यस्मादनन्तरं कुप्वोः कफ्वौ च वर्तते, तदनन्तरं सोपदादौ इति सूत्रं वर्तते इति सूत्रक्रमः किञ्चित् अस्माभिः बुद्धौ स्थापनीयः। अग्रे सरलतायै विषयः अस्माकं सविधे, नाम सरलतायै भविष्यति इति। भवतु नाम तर्हि तत्र सः इति प्रथमान्तम् इत्युक्तं, तत्र कस्य? स इति अकारान्तस्य प्रथमाविभक्तेः एकवचनं भवति, परन्तु तत्र यः अकारः अस्ति सः अकारः उच्चारणार्थः केवलः वर्तते। वस्तुतः तत्र व्यञ्जनमेव विवक्षितं वर्तते। अस्तु, अपदादौ इति अग्रिमं पदमुच्यते। तत्र अपदादौ इत्यस्य विग्रहः अत्र कथं वक्तव्यः इति चेत्, पदस्य आदिः पदादिः, एवं किल? तस्मिन् पदादौ। समीचीनं। सप्तमीविभक्तेः एकवचनं प्रकृते भवति। न पदादिः अपदादिः, तस्मिन् अपदादौ, एवं रीत्या सप्तम्यन्तम् इदं पदं भवति। सम्यक् प्रकृते उच्यते किं? कुप्वोरित्यनुवर्तते। नाम साक्षात् प्राक्तनं सूत्रं वर्तते खलु, किं? कुप्वोः कफ्पौ च, तस्मात् सूत्रात् कुप्वोः इति अनुवर्तते। ततः अपदादौ इति तद्विशेषणं, नाम कुप्वोः इत्यस्य विशेषणं भवति। तद् किम्? अपदादौ इति। सम्यक्। अग्रे गच्छामः। द्वित्वे एकवचनम् आर्षं, प्रत्येकाभिप्रायं वा एकवचनम् इति। एवं किल? द्वित्वे एकवचनम् आर्षं क्व? अपदादौ इति। अपदादौ इति द्वित्वं खलु उक्तम्। क्षन्तव्य, अपदादौ इति सप्तम्यन्तं खलु उक्तं। किं तद्? तद् कस्मिन् वचने अस्ति इति चेत् एकवचने अस्ति। तत्र कुप्वोः इति यद् अनुवर्तते तद् कस्मिन् वचने अस्ति? तद् द्विवचने अस्ति, एवं खलु? अतः कुप्वोः इति यद् अनुवर्तते तद्विवचने वर्तते। तस्य प्रकृते तद् सप्तम्यन्ततया एव अपेक्षा वर्तते। तत् सूत्रार्थं ज्ञात्वा स्फुटीभविष्यति। अपि च प्रकृते यद् विशेष्यपदं वर्तते, कुप्वोः इति विशेष्यपदं किल? अपदादौ इति तद्विशेषणं। सत्यं सत्यं। कुप्वोः इति यद् अनुवृत्त्या लब्धं तद्विशेष्यपदम्, अपदादौ इति प्रकृतसूत्रे यद् वर्तते तद्विशेषणपदं वर्तते। कथं तस्य विशेषणत्वं? यतः कुप्वोः इति यद् अनुवर्तते द्विवचने, प्रकृते तु एकवचने अस्ति। अतः यल्लिङ्गं यद्वचनं याच विभक्ति इत्यादि नियमेन कथं विशेष्यविशेषणयोः भिन्नवचनं प्रकृते?
इति चेत् तदुच्यते द्वित्वे एकवचनम् आर्षम् इति। नाम द्वित्वकथनाय अथवा द्वित्वार्थे एकवचनम् अपदादौ इति यदुक्तं वर्तते, यच्च अपदाद्योः इत्येवं येन एवं रीत्या भवितव्यमासीत्, अतः तथापि तत्र एकवचनमेव प्रयुक्तमिति चेत् तद एकवचनं प्रकृते आर्षं वर्तते। प्रत्येकाभिप्रायं वा एकवचनम् इति वा समाधेयम्। अर्थात् अपदादौ इति ककारेण सह सम्बद्धं भवतु, तदनन्तरं नाम एकवारं ककारेण सह सम्बद्धः भवतु, अथवा कु कवर्गः कवर्गेण सह सम्बद्धः भवतु, तदनन्तरं द्वितीयवारं पवर्गेण सह सम्बद्धः भवतु इति। ततः परम् एकैकेन सह तत्र अन्वयेन अथवा अन्वयमुखेन सह सम्बद्धः भवतु, एतदर्थं वा तत्र एकवचनं प्रयुक्तं। तर्हि अर्थः कः आगमिष्यति? अपदादौ कवर्गे परे, अपि च अपदादौ पवर्गे परे इत्येवं रीत्या अर्थः आगमिष्यति। यदि तु उभयोः युगपत् तत्र ग्रहणं कर्तव्यं तर्हि अपदाद्योः इति वस्तुतः वक्तव्यं सूत्रे, परन्तु तथापि एकवचनत्वं यत् प्रयुक्तं तद् एकवचनं प्रकृते आर्षत्वात् समाधेयम् इत्युच्यते, एवं खलु? अतएव उक्तवान् एकवचनम् आर्षम् इति। ततः अग्रे कथयति, विसर्जनीयस्य इत्यपि अनुवर्तते। समीचीनं। कुतः विसर्जनीयस्य? सः इत्यस्मात् सूत्रात् विसर्जनीयस्य इत्यस्य अपि अनुवर्तनं भवति इत्यर्थः। सम्यक्। तदाह नाम एतावत् सर्वमपि अत्र विचार्य ततः परं सूत्रार्थम् आह, सूत्रार्थं कथयति इति। विसर्जनीयस्येत्यादिना मूले पश्यन्तु। विसर्जनीयस्य सः स्यात् अपदाद्योः कुप्वोः परयोः इति। नाम कश्चन क्वचित् तादृशः विसर्गः यदि अस्ति, तस्मात् परतः तादृशः कवर्गः पवर्गो वा वर्तते, यः अपदादिः अस्ति, कस्यचित् पदस्य आद्यः नास्ति, सः पदस्य आदित्वं न भजते, सः कवर्गवर्णः अथवा सः पवर्गवर्णः, तदैव तस्य विसर्जनीयस्य सत्वं भवति इत्यर्थः। समीचीनम्। ततः अग्रे सूत्रार्थः ज्ञातः। अग्रे कथयति, कुप्वोः इत्यस्यायमपवादः। नाम कुप्वोः कफौ च, इतः प्राक्तनमेव यत् सूत्रम् अस्माभिः पठितं तस्य अयम् अपवादो भवति इत्यर्थः। समीचीनम्। इदानीं यानि उदाहरणानि अग्रे साधनीयानि वर्तन्ते, तेषाम् उदाहरणानां तत्र साधनाय इदं ज्ञातव्यं भविष्यति यत् कथं तत्तद् उदाहरणे परतः विद्यमानः, नाम विसर्गात् परतः विद्यमानः कवर्गः अपदादिः भवति, कथञ्च विसर्गात् परतः विद्यमानः पवर्गवर्णः अथवा पवर्गः अपदादिः भवति। तदर्थं तत्र काचित् व्यवस्था अत्र पठनीया। वस्तुतः रूपाणि अग्रे साधयिष्यन्ते। पयस्पाशं यशस्कल्पं यशस्कं यशस्काम्यति इति। तत्र सर्वत्रापि वयम् अग्रिमेण विवरणेन इदं ज्ञास्यामः यत् कथं तत्र विसर्गात् परतः अपदादिः कवर्गो वा पवर्गो वा लभ्यते। तदर्थम् अग्रे एकं वार्तिकम् अत्र उच्यमानं वर्तते। तद्वार्तिकम् अग्रे अस्माभिः पठिष्यते। तच्च वयं विस्तरेण सवार्तिकम् अग्रिमे पाठे पठिष्यामः। अधुना तावत् अद्यतनपाठस्य अत्रैव वयम् उपसंहरणं कुर्मः। एवञ्च तत्र मङ्गलमादौ भवति। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च विसर्गसन्धिप्रकरणस्यास्य अयं प्रथमः पाठः सम्पन्नतां गतः। सम्यक्।
अग्रिमे पाठे पुनः उपस्थिताः भविष्यामः। नमः सर्वेभ्यः श्रोतृभ्यः।